भगवद्गीता। श्रीमद्भगवद्गीता। अथ त्रयोदशोऽध्यायः। अथ त्रयोदशोऽध्यायः। श्रीभगवानुवाच। श्रीभगवानुवाच। समं सर्वेषु भूतेषु। समं सर्वेषु भूतेषु। तिष्ठन्तं परमेश्वरं। तिष्ठन्तं परमेश्वरं। विनश्यत्स्व विनश्यन्तं। विनश्यत्स्व विनश्यन्तं। यः पश्यति स पश्यति। यः पश्यति स पश्यति। ॐ तत्सदिति। ॐ तत्सदिति। श्रीमद्भगवद्गीतासु। श्रीमद्भगवद्गीतासु। उपनिषत्सु। उपनिषत्सु। ब्रह्मविद्यायां। ब्रह्मविद्यायां। योगशास्त्रे। योगशास्त्रे। श्रीकृष्णार्जुनसंवादे। श्रीकृष्णार्जुनसंवादे। क्षेत्रक्षेत्रज्ञविभागयोगो नाम। क्षेत्रक्षेत्रज्ञविभागयोगो नाम। त्रयोदशोऽध्यायः। त्रयोदशोऽध्यायः।